व्याख्या मुद्राम करसर सृजई पुस्तकम शंख चक्रे बिभ्रत भिंडस फटिक रुचिरे पुंडरीके निषण्णः अमलान श्री रमृत विशदे रंशभ प्लावयन् माम आविर्भूया धनक महिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरे परमात्मने प्रणत क्लेश नाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम विद्यामुख पटले संबद्धा समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयः सज्जनः एतस्य संस्कृत शौर्यम इत्यामुख पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य द्वितीयाध्यायस्य तृतीय पादस्य चर्चा प्रचलति। तत्रादौ सप्तमी पंचम्यौ कारक मध्ये कर्म प्रवचनीय युक्ते द्वितीया यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी गत्यर्थ कर्मणि द्वितीया चतुर्थौ चेष्टाया मनध्वनि एवं भूतानां सूत्राणां विषये अद्य चर्चा भविष्यति। तत्रादौ सप्तमी पंचम्यौ कारक मध्ये इति सूत्रं वर्तते। अत्र कालाध्वनोरत्यन्त संयोगे इति सूत्रात् कालाध्वनो इत्यस्य अनुवर्तनं भवति। कारकयोः मध्ये यौ कालाध्वानौ ताभ्यां सप्तमी पंचमी पंचम्यौ विभक्ति भवतः इति एतस्य सूत्रस्य अर्थः। यथा अद्र उदाहरणं वर्तते अद्य भुक्त्वा देवदत्तः द्वहे भोक्ता द्व्याद्वा भोक्ता। अत्र कालवाची शब्दः वर्तते द्व्यः शब्दः। अत्र द्व्यः शब्दः अत्र पञ्चमी पञ्चमी भवति सप्तमी भवति। अत्र कारकद्वयं तस्य मध्ये अयं वर्तते अद्य अयम् अद्य भुक्त्वा देवदत्तः द्वहे भोक्ता। अत्र कर्तृकारकं देवदत्तः इति पदम् एवमेव भोक्ता इति पदं वर्तते। अनयोः मध्ये अत्र द्वयोः कारकयोर्मध्ये देवदत्तस्य द्वः शब्दस्य सत्त्वात् अत्र पञ्चमी सप्तमी युक्तो व्यक्ती भवतः। एवं तत्र त्रः शब्द शब्दाद्य अद्य भुक्ता देवदत्ता त्रये त्रयाद्वा भोक्ता अत्रापि तथैव भवतु। अत्र कर्तृ शक्त्योर मध्ये अत्र द्वः शब्दः त्रः शब्दः कालवाचकः शब्दः वर्तते। एयम् इहस्था अयम् इश्वासः क्रोधे लक्ष्यं विद्यति क्रोशा लक्ष्यं विद्यति। इहस्था अयम् इश्वासः क्रोशे लक्ष्यं विद्यति। अत्र क्रोश शब्द अध्ववाची वर्तते। स च कर्तृकर्मणोः मध्ये वर्तते। अतः क्रोश शब्द तत्र एकदा सप्तमी भवति एकदा पंचमी भवति। अत्र कर्तृकर्मणोः कायकयोः मध्ये कर्मापादानयोः कर्माधिकरणयोः मध्ये अत्र क्रोश शब्द वर्तते। तस्य अत्र पंचमी सप्तमी व्यक्ति भवता संख्यातानुदेशो न भवति। अत्र संख्यातानुदेशः इत्यस्य अनुवर्तनम् अत्र न भवति। कथम् अस्वरितत्वात् तत्र स्वरितत्व प्रतिज्ञा नास्ति इति कृत्वा तस्य अनुवर्तनं भवति इति एतस्मिन् सूत्रे प्रतिपादितं काशिकाकारेण। भाष्यकारः अत्र किं विचारयति इति तावत् विचारणीयं वर्तते। पार्श्वे विचारः वर्तते कारक मध्ये इत्यस्य किं तात्पर्यम्। तत्र कारक मध्ये इत्येव तस्य कथनं भवति अथवा कारक शब्दः क्रियापरः इति मत्वा क्रिया मध्ये एवं रीत्या अत्र सप्तमी पञ्चमी विभक्तः कालवाचिक शब्दात् अर्धवाचिक शब्दात् क्रिया सम्बद्धे इत्यर्थं कृतवान् वार्तिककारः अर्थात् क्रिया मध्ये इति वक्तव्यम्।
सप्तमी पंचम्यो कारक मध्ये इत्यस्य स्थाने क्रिया मध्ये इति वक्तुं इहाप यथा स्यात् अद्य देवदत्तः भुक्त्वा द्वहात् भोक्ता द्वहे भोक्ता अत्रापि स्यात्। यतो हि अत्र क्रिया मध्ये वर्तते, अत्र अत्र भुक्त्वा इति त्वान्त क्रिया वर्तते, अनन्तरं भोक्ता इति तत्र लुट लकारस्य क्रिया वर्तते। उभयोः क्रिययोः मध्ये अत्र वर्तते कालवाचि शब्दः द्वे शब्दः, तस्मात् सप्तमी पंचमी इति एतौ भवतः एवं समाधानमत्र विहितम्। कारक मध्ये इत्युच्यमाने इहैव स्यात् इहस्था अयम इश्वासा क्रोशात लक्ष्यम विद्येत क्रोशे लक्ष्यम विद्ये अत्र तु स्यात् किन्तु तत्र न भवतु अर्हति। यम च विद्यत यतस्य विद्यत तयोस्तन मध्यम भवति यस्य विद्यत यम च विद्यति यतस्य विद्यति तयोः तन मध्यम भवति स्मादेतोः अत्र ग्रहणम आवश्यकं प्रतीयते। तत्र प्रश्नो भवति यत क्रिया मध्ये इत्येव स्वीकरणीयम्, कारक मध्ये वा इत्येव स्वीकरणीयम्। यतो हि क्रिया मध्ये इति करणीयम् इति वार्तिककारः कथितवान्, तस्य विषये भाष्यकारः तस्य व्याख्यानम् अपि कृतवान्, अनन्तरं कथयति न वक्तव्यम्, अर्थात् क्रिया मध्ये इति न वक्तव्यम्। नान्तरेण साधनं क्रियायाः प्रवृत्तिर्भवति। तत्र यावत् साधनं नास्ति तावत् क्रियायाः तत्र क्रियायाः विषये तत्र ज्ञानं न करणीयं, न स्वीकरणीयम्। नान्तरेण साधनं क्रियायाः प्रवृत्तिर्भवति, साधनं विना अर्थात् कारकं विना कस्याश्चिदपि क्रियायाः प्रवृत्तिर्न भवति। क्रिया मध्ये चेत् कारक मध्यम अपि भवति, न क्रिया मध्ये इत्युच्यते तर्हि स्वयमेव कारक मध्ये इत्यस्य अर्थः तस्य आयाति, कारकं विना तत् प्रयोगस्य विहालमेव भवितुम् अर्हति। अतः अत्र किं करणीयम्? भाष्यकारः प्रतिपादयति कारक मध्ये इति यत् कथनं वर्तते भगवतः पाणिने तदेव उचितम्। काल भेद भिन्न भुज क्रिया नुमित शक्ति भेदाश्रय मध्य विवेदेश एवं तत्र समाहित इत्थम् केवलं क्रिया मध्ये इति सूत्रे करणीयं, कारक मध्ये वा इति सूत्रे करणीयं, क्रिया मध्ये इत्यर्थे सत्यपि तत्र स्वरूपं भवेत्। एवं रीत्या तत्र प्रतिपादनं वर्तते। अग्रे तत्र सूत्रमस्ति कर्मरचनीय युक्ते द्वितीया। एतस्मिन् विषये तत्र काशिकाकारः प्रतिपादयति कर्मचनीयैः युक्ते, कर्मचनीय कर्मचनीय युक्ते इत्यत्र कर्मचनीय संज्ञकः ये प्रादयः सन्ति संज्ञकाः तैः युक्ते तेषां योग इत्यर्थः। द्वितीया विभक्तिर्भवति, कस्मात् भवति? प्रातिपदिकात्। द्वितीय विभक्तिर्भवति अनुलक्षणे शाकल्यस्य संहितायाम् अनुप्रावर्षत्, अत्र अनुलक्षणे अर्थे वर्तते। अत्र अनु इत्यस्य अनुलक्षणे इति सूत्रेण अत्र कर्मचनीयसंज्ञा भवति। शाकल्यस्य संहितायाम् अनुप्रावर्षत्, संहिताम् अनुप्रावर्षत्, अनित्यस्य क्रोचनीय संज्ञायाः सत्त्वात् क्रोचनीय युक्ते द्वितीया इति सूत्रेण द्वितीया भवति। तेन अत्र जीवनं भवति अनुलक्षणं सहितामनुप्रवासः। अत्र
शाकल्य से संहिताम अनुप्रावर्ष साकल्य से संहिताम अनुप्रावर्ष अनंतर में तत्र वृष्टि संजाते आगस्त्यम अन्वसिंचत प्रजा आगस्त्यम अन्वसिंचत प्रजा इत्यत्रापि तथैव अत्र अब अगस्त्य अगस्त्यस्य तत्र आगस्त्यम अन्वसिंचत प्रजा आगस्त्यम प्रजा अन्वसिंचत इति अत्र अत्रापि लक्षणे अर्थे अनुवर्तते अनुलक्षणे इति सूत्रेण तत्र वचनीय संज्ञा भवति द्वितीया सूत्रेण तत्र द्वितीया व्यक्तिर् भवति अत्र कश्चन नूतनः विचारः भगवता भाष्यकारेण विहिता वर्तते प्रवचनीय युक्ते द्वितीयादिभिश्च लक्षणादिषूपसंख्यानं सत्वी पञ्चम्यो प्रतिषेधार्थ एतानि वार्तिकानि अत्र कथितानि सन्ति एतेषां वार्तिकानां व्याख्यानं तो कर्वचनी युक्ते प्रत्यादिभिश्च प्रतिपरि अनुवा इति प्रत्यादिभिश्च लक्षणादिषु उपसंख्यान लक्षणे भूताख्यान भाग विवसा प्रतिपरि प्रतिपरि अनुवा इति सूत्र रणु उपख्यानम सप्तमी पंचम्यो प्रतिषेधात् तत्कथनमर सप्तमी विभक्ति पंचविभक्ति न भवेति इति कथन से आशय कर्वचनी युक्ते प्रत्यादिभिश्च लक्षणादिषु उपसंख्यानम कर्तव्यम् वृक्षं प्रति वित्तोत्ते विद्युत यथा अत प्रत्यादि योगे यत लक्षणादि अर्थाय ये संत तेषाम अर्थे एव एतानि तत्र अत्र करवचनीय संज्ञा भवति अत्र लक्षणे तु मुक्ताख्यान भाग विशा प्रत्यायो नव इति सूत्रे अनन्तरं तत्र उपस्थापनं भवति एव तो प्रत्यादिभिश्च लक्षणादिषु उपसंख्यानं कर्तव्यम् अर्थात् प्रत्यादिभिः योगे लक्षणादिषु अर्थेषु उपसंख्यानं कर्तव्यम् अर्थात् प्रातिपदिकात् तत्र द्वितीयादेव अभियुक्त्या स्युः इति एकत्र से वृक्षं प्रति विद्योत्ते विद्युत वृक्षम परि विद्योतते विद्युत वृक्षम अनुविद्योतते विद्युत अत्र त्रिषु लक्षणेषु सर्वत्र अत्र कर्वचनीय संज्ञायां दातायां कर्वचनीय युक्ते द्वितीया इति सूत्रेण तु द्वितीया भवति एवं साधुरदेव दत्तः मातरं प्रति साधुरदेव दत्तः मातरं अनु इत्यत्रापि तथा भवति एतत् सूत्रस्य प्रयोजनं किं वर्तते प्रयोजनमस्ति सप्तमी पंचम्यौ प्रतिषेधार्थम सप्तमी पंचम्यौ मा भूताम साधनुपणाभ्याम अर्चायाम सप्तम प्रते इत्यस्य एव अत्र सप्तमी अत्र साधुर देवदत्तो मात्रम प्रति साधुर देवदत्तः मात्रम परि साधुर देवदत्तः मात्रम अनु एव सर्वेषु स्थलेषु लक्षणेतो मुक्ताख्यान भाग विवसा प्रतिपर्यन वह इति सूत्रेण क्रोजनीय संज्ञायां धातायां क्रोजनीय सूत्रेण द्वितीय व्यक्ति भवति अग्रे तत्र विचार होती तत्र साधुर देवदत्तः मात्रम अनु परि साधुर देवदत्तः मात्रम प्रति साधुर देवदत्तः मात्रम परि साधुर देवदत्तः मात्रम अनु एव रूपेण तत्र व्यवहार क्रियते किं प्रयोजनम् सप्तमी पंचम्यो प्रतिषेधार्थम् सप्तमी पंचम्यो पंचम्यो मा भूता इति कथनं भवति अर्थात् अत्र प्रतिपरि अनु एतेषां पुनः एवम् अत्र
मूलकारः कथयति सप्तमी पंचो मा भूताम् एतदर्थम् इत्युक्तं वर्तते साध किं वर्तते साध निरूपणाभ्याम् अर्चायां सप्तमी इति सप्तमी कथनं वर्तते पंचम पंचम्यां पंचम्यपां परिभिः इति सूत्र अत्र पंचव्यक्ते प्राप्ति भवति भवति एवम् अत्र प्रश्नः भवति यदा एवं भूतानि तत्र एवं कथनमस्ति किं प्रयोजनं प्रश्नः भवति एतस्य विषये प्रयोजनविषये उच्यते सप्तमी पंचम्यो प्रतिषेधार्थम् अत्र सप्तम्यन्त विभक्ते अत्र सप्तमी पंचम्यो प्रतिषेधार्थम् अत्र प्रतिषेधार्थम् वर्तते ताभ्याम् अंगौ एवम् अत्र सप्तमी पंचम्यो मा भूतम् एतदर्थम् अत्र सूत्रद्वयं दत्तमस्ति साधनिरूपणाभ्याम् अर्चायां सप्तमी इत्येव सूत्रं स्वीक्रियते भाष्यकारेण यतो हि सप्तमी पंचम्य प्रते इति एव रूपेण तत्र सूत्रं वर्तते तत्र पूर्वं सूत्रमस्ति संख्या पंचम्य पांग परिभिः इति पंच तत्र अयम् अर्थः अप्रहेलि इति वर्तते एवं पंचम्य पांग परिभिः इति पंच विभवति तथैव तत्र वर्तते एवम् अग्रे तत्र विचारः प्रचलति तत्तर्हि वक्तव्यम् न वा वक्तव्यम् उच्यते न वक्तव्यम् उक्तं वा किमुक्तम् एकत्र तावत् उक्तम् अप्रतिरे इति उक्तम् आसीत् एवं प्रश्न तत्तरी वक्तव्यम् उच्यते न वक्तव्यम् उक्तम् वा किमुक्तम् एकत्र तावत् उक्तम् अप्रते अप्रते अर्थात् प्रति विषये अत्र अन्यस्य सूत्रस्य प्रयोगः अत्र न प्राप्नोति अतः अत्र द्वितीया व्यक्तिरेव भवति इत्यर्थः अप्रतेः इति वर्तते एवम् अत्र उच्यते उक्तं वा किमुक्तम् एकत्र तावत् उक्तम् अप्रते पञ्चम्यप्रते इति तत्र लिखितं वर्तते तदनुसारेण अयम् खलु अपशब्दः अदृष्टापचारः वर्तमानार्थे एव अदृष्टापचारः न दृष्टः अपचारः येन असौ अदृष्टापचारः वर्जन सार्थ एव सार्थं तत्र कथं वर्तते अयं खल्वपि अपशब्दः अदृष्टापचारः वर्तमान एव अर्थः एवम् अत्र उच्यते यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्त यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी इति अपरं सूत्रं वर्तते एतस्य व्याख्यानं स्वयमेव तत्र कैयटः करोति एवम् अग्रे अत्र काशिकाग्रन्थे विचार्यते यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी कर्मवचने युक्ते इत्यस्य अनुवृत्तिर्भवति यस्मादधिकं यस्य चेश्वरवचनं कर्मवचने युक्ते तत्र सप्तमी विभक्तिर्भवति यथा उपकार्यां द्रोणः
उपनिषके कार्षापण यस्य चेष्टवचनम् इति सज इति स्वस्वामिनोर द्वयोरप पर्यायेण एवं अत्र विचार प्रवर्तते। उपखार्या द्रोण उपनिषके कार्षापण यस्य चेष्टवचनम् तत्र इति स्वस्वामिनोरंग द्वयोरपि उत्पत्ति अग्रे भविष्यति एवं अत्र समाधानं विहितं वर्तते यस्य चेष्टवचनम् इति स्वस्वामिनोर्द्वयोरपि पर्यायेण सप्तमी विभक्तिर्भवति अधिब्रह्मदत्ते पञ्चालाः अभि पञ्चालेषु एवं अत्र तादृशः विचारः संजातः। द्वितीयापवादः योगः अत्र द्वितीय इत्यस्य अपवादनार्थम् अयं योगः प्रवर्तः इत्यत्र विचारः काशिकाग्रन्थे संजातः। भाष्यकारः एतस्मिन् विषये किं प्रस्तौविता विचार्यते कथमिदं विज्ञायते यस्य चैश्वर्यम् ईश्वरता ईश्वराभावः तत् कथं करोचनीय युक्तादिति एवम् अत्र प्रश्न भवति कथमिदं विज्ञायते यस्य चैश्वर्यम् ईश्वरता स्वरभावः तस्मात् क्रमचनीय युक्तात् इति भावः एवम् अत्र कश्चन विचारः सञ्जायते। एतस्मिन् विषये अत्र पूर्वं पश्यामस्तावत् काशिकाकारः काशिकाग्रन्थे किं लिखितमस्ति यस्मादधिकं यस्य चेष्टवचनं तत्र सत्य कृष्णे युक्ते इति वर्तते यस्मात् अधिकं यस्य चेष्टः वचनं कर्मसिद्धि अत्र यस्मादधिकं यस्य चेष्टवचनं कर्मणि युक्ते तृतीय सप्तमी विभक्तिर्भवति अत्र किमुच्यते यस्मादधिकं तत्र सप्तमीति काशिकाग्रन्थे कर्मवचने युक्ते द्वितीया इति सूत्रस्य अत्र अनुवर्ति भवति यस्मादधिकं यस्य चेष्टवचनं कर्मवचनैः युक्ते तत्र एवम् अत्र विचारः चलति एतस्य सूत्रस्य अर्थः भवति यस्मादधिकं यस्य चेष्टवचनं कर्मवचनीयैः युक्ते तत्र सप्तमी विभक्तिर्भवति एव अत्र विचारयति। प्रयोगः वर्तते उपखार्याः द्रोणः उपनिषके कार्षापणम् अग्रे किमस्ति कर्मचने युक्ते इति वर्तते यस्मादधिकं यस्य चेष्टवचनं कर्मचने युक्ते द्वितीया भवति तत्र सप्तमी विभक्तिर्भवति उपखाया एवम् अग्रे तत्र विचारः भवति कर्मचनीयुक्ति इति वर्तते यस्मादधिकं यस्य चेष्टवचनं तत्र अग्रे किं भवति एवं यस्मादधिकं यस्य चेष्टवचनं कर्मचनीयुक्ते तत्र सप्तमी विभक्तिर्भवति उपकार्यां द्रोणः उपनिषके काशात्र यस्य चेष्टवचनं इति स्वस्वामिभावनो द्वयोरपि पर्यायेण सप्तमी भवति व्यक्तिर्भवति अधिब्राह्मणे पञ्चालाः अधिपाञ्चालेषु तत्र ब्रह्मदत्तः एवम् अत्र विचारः कश्चन काशिकग्रन्थे सञ्जातः।
आशय का कीदृश विचार अत्र समागत है तत्र विचार्य अत्र श्रुतम यद वर्तते यस्मादधिकम यस्य चेष्टो वचनं पुत्र सप्तमी एतस्मिन् विषये उच्यते कथमिदं विज्ञायते यस्य चैश्वर्यम् ईश्वरता तो एवं अत्र विचार कीदृश वर्तते तत्र तावत् यस्मादधिकं यस्य चेष्टो तत्र सत्यमिति विषये पश्यामस्तव अत्र विचार यह काशिका ग्रंथे भीता करुणयुक्त इति वर्तते यस्मादधिकं यस्य चेष्टो वचनं करुणयुक्ते तत्र सत्यं व्यक्तिर्भवति उपकार्या द्रोण उपनिषके कारशापणम् यश चेसर्वचन इति सो स्वामी द्वयोर पर्यायणे सप्तमी विभक्तिर्भवति अधि ब्रह्मदत्ते पंचाला अधि ब्राह्मणेषु ब्रह्मदत्ता एव रूपेण तत्र अयम् तत्र षष्ठी विशेषोपि तत्र कथितः वर्तते भाष्यकार अत्र प्रतिपादयते एतस्मिन् वार्तिके अत्र सूत्र विषये कथमिति विज्ञायते यस्य चेश्वरम् ईश्वरता ईश्वर भाव तस्मात् प्रवचनीय युक्तात् इति एतस्य ज्ञानं कथं संजातम् यस्य च ऐश्वर्यम् ईश्वरता ईश्वर भाव तस्मात् प्रवचनीय युक्ता तं रूपेण तत्र प्रतिपादित एवं अत्र कथितवान् किन्तु किं भवति साम्प्रतम् अत्र आयुषति यस्य स्वस्य ईश्वर अर्थात अत्र व्यक्तेः ग्रहणम् यस्य स्वस्य ईश्वर तस्मात् क्रोचने युक्तात् इत्यर्थः एवं रूपेण अत्र समाधानम् अत्र विहितमासीत् अग्रे वार्तिकं वर्तते यस्य चेश्वरवचनम् इति कर्तृनिर्देशात् निर्देशात् च चेद् व्यवधान तत्र चेद अवचना सिद्ध एवं प्रतिभा यस्य चेश्वरवचनम् इति कर्तृनिर्देश यस्य चेश्वरवचनम् इत्यत्र यः कर्तृनिर्देशः वर्तते चेत् अवचना सिद्ध एवं अग्रे विचार्यते यस्य चेश्वरवचनम् इति कर्तृनिर्देशश्चेत् अवचनात् सिद्धम् अर्थात् यत् यस्य चेश्वरवचनम् इति यत्र कर्तृनिर्देशः वर्तते तद्विषये उच्यते यस्य च ईश्वरवचनं कर्तृविशेषं मन्यते एवम् अत्र भाष्यकारः विचारयति यस्य चेश्वरवचनम् इति कर्तृनिर्देशश्चेत् अवचनासिद्ध यस्य चेश्वरवचनम् कर्तृनिर्देशः चेत् अन्तरेण वचनम् सिद्धम् अर्थात् कस्यचित् वैङ्क् विशेषस्य तत्र कथनं स्वयमेव भवति अनेन कथने अधि ब्राह्मण ब्रह्मदत्ते पञ्चालाः अधूतास्ते भवन्ति ते तस्मिन् भवन्ति सत्यमेवेतत् नित्यं परिगृहीतव्यं परिगृहीत्रधीनं भवति अत्र एवम् एतस्य व्याख्यानं विदाति किं विदाति अत्र तस्मिन् विषये कथयति यत्र ईशिताय कर्तृत्वेन अभिमतत्वेन स्वामिनः सप्तमी इत्युक्तं भवति ईक्षितात् न कर्तृत्वेन अभिमतः तेन स्वामिनः सप्तमी इत्युक्तं वर्तते अत्र नित्यं परिगृहीतव्यं परिगृहीत्रधीनं भवति सर्वं
तदधीन समर्पते एवं रूपेण तथा भवति। एवं अत्र विचार्यते यस्य चेश्वरवचनम् इति कर्त्रे देशश्चेत् अवचनात् सिद्धम् अर्थ वचनम् विनैव सिद्धम् स्यात्। यस्य चेश्वरवचनम् इति कर्त्रे निर्देश चेत् अंतरेण पचनम् सिद्धम् अपि ब्रह्मदत्ते पञ्चालाः इत्यपि विचारः भवति। आधृतास्ते तस्मिन् भवन्ति स्थाल्यम आता बोलती सत्वे तत् नित्यम परिग्रहितव्यम परिग्रहित्रधीनम भवति अर्थात एतस्य प्रयोगः तस्मिन् कर्म विशेषे भवति। प्रथमानुपत्तिस्तु प्रथमानुत्पद्यते कुतः कारत्र पक्षशे तत्र अत्र पक्षः पञ्चालिभ्यः प्रथमानुपद्यते कुतः पञ्चालेभ्यः इत्थम् अत्र विचारः भवति। एवं प्रथमानुपपत्तिस्तु प्रथमानुपपद्यते कुतः पञ्चालेभ्यः भवति तत्र प्रथमा न भवति का तर्हि स्यात् षष्ठी सप्तम्यौ एवम् अग्रे तत्र विचारः वर्तते का तर्हि स्यात् यदा तत्र स्मरणं स्यात् तर्हि का विभक्तिः स्यात् षष्ठी सप्तम्यौ स्वामीश्वराधिपतिदायादसाक्षिप्रतिभिः प्रसूतश्च अत्र षष्ठीमी सप्तमी उभयोः विभक्त्योः विधानं वर्तते न तत्राधिशब्द प्रयुज्यते। एवं प्रश्नः भवति यदा प्रथमानुपत्तिः न कर्तुं शक्यते तत्कार्यम् एवम् अत्र विचारः सञ्जातः यस्य चेश्वरवचनं कर्तृनिर्देशश्च चेत् अवचनासिद्धम् इति कथयति। यस्य चेश्वर वचनम् इति कर्म निर्देश अत्र कर्तरि निर्देश वर्तते चेत् तर्हि अवचना सिद्धम् वचनम् विनैव तत्र सिद्धि भवितुम् अर्हति इत्थम् प्रतिपादितम् अत्र। अत्र उच्यते स्ववचनात् सिद्धम् एवं तर्हि स्ववचनात् सिद्धम् अधि स्वं प्रति कर्वचनीय संज्ञा भवति अतः स्ववचनात् सिद्धं भविष्यति। अधिरीश्वरः इत्यत्र ईश्वर ग्रहणम् अपनीय अधि आधि स्वे इति तत्र वार्तिकं करणीयम् तत्र स्वमेष प्रत्यधि कर्मरचनीय संज्ञा तस्य तस्माद् एव अनेन सप्तमी विधीयते एवं वारं वारं तत्र प्रतिपादयते तत्र खमेव स्वमेव प्रत्यधि कर्मरचनीय संज्ञा न तु अत्र विचारः अत्र व्याख्यातिकयटः अधिरीश्वर इत्यत्र अधेर ग्रहणम अपनीय आधि स्वे इति वक्तव्ये रूपेण कथयति तत्र स्वमेव प्रत्यधिः कर्मचनीय संज्ञः तस्माद् एव अनेन सत्यं विधीयते तेन स्वामिनं प्रति अधेः कर्मचनीयत्वाभावात् ततः द्वितीयः अभावः तेन अधिपञ्चालेषु ब्रह्मदत्त इति सिद्धं भवति। अधि ब्रह्मदत्ते पञ्चालः इति शोभनं नास्ति इत्यर्थः इत्थं प्रतिपादितवान्। अग्रे गत्यर्थकर्मणि
एवं तदेव न तत्र एवम अपि यदा ब्रह्मदत्ते अधिकरणे सत्तमी तदा पंचालेभ्यो द्वितीय प्राप्नोति गजनियुक्ते इति प्रतिपादितमस्ति। कदम उपदिव्यक्ते कार्य विभक्ति वलीयसी अत्र उपदिव्यक्ति भवति क्रमचनीय संज्ञानुसारेण तद द्वितीय विधानम कार्य विभक्ति भवति कस्यचिदपि विषये आतानं तत्र मत्वा अत्र क्रमचनीय संज्ञा विषये अपि अत्र द्वितीय तत्र विभक्ति भवति। अग्रे वार्तिकं वर्तते सूत्रं वर्तते गत्यर्थ कर्मणि द्वितीय चतुर्थ चेष्टाया मन ध्वनि इति तत्र सूत्रं वर्तते। एतस्य विषये अत्र काशिकाकारः प्रतिपादयति यत् गत्यर्थानां धातूनां चेष्टा क्रियाणां अत्र क्रिया चेष्टा रूपा क्रिया अत्र वर्तते परिस्पंद क्रियाणां कर्मणि कारके अध्वन वर्जिते द्वितीय चतुर्थे प्रयतः अर्थात गत्यर्थ जो गत्यर्थ का यह धातु सह चेष्टा क्रियाणां परिस्पंद क्रियाणां कर्मणि कारके अध्व वर्जिते द्वितीय चतुर्थे इति द्वे अपि विभक्ति तस्मात् भवतः। अतएव अत्र कथयति ग्राम गच्छति ग्रामाय गच्छति ग्राम भ्रजति ग्रामाय भ्रजति एवं भवति। गत्यर्थ ग्रहणम किम् ओदनम पचति कर्मणि इत्येव अश्वेन भ्रजति चेष्टायाम् इति एवं तत्र तत्र विचारः प्रवर्तते। अनध्वनि इति किम् अध्वानं गच्छति अनध्वनि इत्युक्ते अध्वानं गच्छति अत्र द्वितीय चतुर्थी व्यक्ति न भवता है। आस्थित प्रतिषेध चायम विज्ञेय आस्थित संप्राप्त आस्थित संप्राप्त इत्यर्थ अक्रांत उच्यते यत्र तु उत्पथेन पंथानं गच्छति तत्र भवितव्यमेव चतुर्थ्या पथे गच्छति इति एवं रूपेण अत्र भूयान विचारः कैयटेनापि अत्र विहितः वर्तते। अत्र पश्यामः भाष्यग्रन्थे किं भवति कीदृशः विचारः भाष्यग्रन्थे समागतः इति तावदुच्यते। गत्यर्थकर्मणि द्वितीया चतुर्थचेष्टावरुद्धनि सूत्रविषये भाष्यकारः प्रतिपादयति अध्वन्यर्थग्रहणं कर्तव्यम् अध्वनि अर्थात अध्वयन विषये अर्थ ग्रहण करणीय इयम् आभूत पंथानं गच्छति विवधं गच्छति आस्थित प्रतिषेधश्च आस्थित प्रतिषेध येन असौ आस्थित प्रतिषेध अर्थ गृहीत वर्तते यः उत्पथेन पंथानं गच्छति पथे गच्छति इत्येव तत्र भवितव्यम् एवं तत्र कश्चन विचारः एवं भूतः करणीयः येन तत्र समेषां सामान्येन तेनैव रूपेण अत्र तेषां तत्र स्यात् विचारः तत्तेव अग्रे तत्र विचारः भवति किमर्थं पुनरिदमुच्यते अर्थात् एतत् सूत्रस्य का आवश्यकता वर्तते उच्यते चतुर्थी यथा स्यात् चतुर्थी विभक्तेर्विधानं यथा स्यात् अथ द्वितीया सिद्ध अर्थात् यः चतुर्थी विधानं स्यात् भवतः कथ्यते तर्हि किम् अत्र अन्येषां तादृशः प्रभावः नास्ति वा इति विषये उच्यते। तथैव चतुर्थी स्यात् अथ चतुर्थी विभक्ति स्यात् अथ तृतीया सिद्ध अत्र द्वितीया व्यक्ति सिद्ध होती लिंगा कर्मणि सिद्धा कर्मणि इत्येव वक्तव्य इत्यर्थ चतुर्थ्यपि सिद्धा कथम संप्रदाने इत्येव भवति इत्थम अत्र कश्चन विचार कृतः वर्तते। यदा पूर्वं द्वितीयादि
प्रथमतया उपस्थिति यस्य वर्तते तस्य किं भवति अत्र पूर्वं भाष्यकारेण उक्तं चतुर्थी यथा स्यात् द्वितीय विषय तो तत्र विचारा है जस्म जाता अतः द्वितीय सिद्ध तो उच्यते सिद्ध कर्मणि द्वितीय इति सूत्र चतुर्थ्य सिद्ध चतुर्थ्य सिद्ध होती कथम ग्रामम अभिप्रैति एवं कया क्रियया अग्नि क्रियया क्रिया ग्रहणम अपि तत्र उच्यते अग्रे तत्र उच्यते चेष्टायाम अनध्वन स्त्रियम गच्छति आजाम नयति इत्यत्र अप्रसंग अति प्रसंग स्यात् चेष्टायाम अनध्वनि तो एवं अत्र समाधान रूपेण कश्चन एक अत्र प्रयास विहित है वार्तिक कारण अग्रे भी वार्तिकं भवति चेष्टायाम अनध्वनि स्त्रियम गच्छति आजाम नयति इत्यत्र प्रसंग अत्र विचार न भवतु मर्हेत् उच्यते सिद्धम त्वसंप्राप्त वचनात् सिद्धमेतत् कथम असंप्राप्ते कर्मणि द्वितीय चतुर्थौ इति भवतः एवं विचारः कश्चन अत्र संजातः अग्रे तत्र वार्तिकं वर्तते सिद्धं तु अप्राप्त सिद्धं तु असंप्राप्त वचन सिद्धमेतत् कथम असंप्राप्ते कर्मणि द्वितीय चतुर्थ्यौ च भवतः इत्थम् अग्रे तत्र वार्तिकं भवति अध्वनश्चानपवादः एवं च कृत्वा अनध्वनि इत्येतदपि न वक्तव्यं भवति साम्प्रतम् ये तस्मात् कर्माध्वानं गच्छति अनया रीत्या एतस्य सूत्रस्य व्याख्यानं विहितम् अनन्तरं तत्र चतुर्थी संप्रदाने इति सूत्र विषये विचारः भविष्यति आगामिनि दिने समेषां कृते एतस्य पावनस्य होलिकोत्सव पर्वणः सर्वेषां कृते मम पक्षतः वृद्धापनम् शुभाशंसनम च विद्यते सर्वान् प्रणम्य अत्रैव विरमते सर्वेभ्यो नमः जयतु संस्कृतम् जयतु भारतम्।